ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ సుబ్రహ్మణ్యేశ్వర స్వామిని నమః. భక్తులారా, శ్రీ సుబ్రహ్మణ్య స్వామి వారి అనుగ్రహం కోసం, సర్వదోష నివారణ కోసం, ఆరోగ్యం, ఐశ్వర్యం, విజయాలు మరియు సంతాన సౌభాగ్య ప్రాప్తి కోసం ఇప్పుడు పవిత్రమైన శ్రీ సుబ్రహ్మణ్య త్రిశతి నామావళిని భక్తితో పారాయణం చేద్దాము. భక్తులందరూ మనసారా స్వామివారిని ధ్యానిస్తూ ఈ దివ్యనామాలను శ్రవణం చేయండి. శ్రీం సౌం శరవణభవః శరచ్చంద్రాయుతప్రభః శశాంకాశేఖరసుతః శశిమాంగళ్యరక్షకः శతాయుష్య ప్రదాతా చ శతకోటిరవిప్రభः शचीवल्लभसुप्रीता शचीनायकपूजितः शचीनाथा चतुर्रक्ता दैवदैत्याभिवन्दितः शचीशार्तिहरिश्चैव शम्भुशम्भुपदेशकः शङ्करा शङ्करप्रीता शम्यका कुसुमप्रियः शङ्कुकर्णा महाकर्णा प्रमुखाद्याभिवन्दितः शचीनाथा सुतप्राणा नायका शक्तिपानिमान् शङ्खपाणिप्रिय शम्भो भमषड्गलसुप्रभः शङ्खघोषप्रिय शङ्खचक्रशूलादिकायुधः शङ्खधाराभिषेकादिप्रिया शङ्करवल्लभः शब्दब्रह्मा महच्चैव शब्दमूलान्तरात्मकः शब्दप्रिया शब्दरूपा शब्दनन्ता शचिस्तुतः शतकोटिप्रविस्तारा योजनायतमन्दिरः शतकोटिरविप्रज्ञा रत्नसिंहासनान्वितः शतकोटिमहर्षीन्द्र सेवितो भयपार्श्वभुः शतकोटिसुरस्त्रीणां वृत्तसङ्गीतकौतुकः शतकोटीन्द्रदिक्पाला हस्तचामरसेवितः शतकोट्याखिलण्डादिमहाब्रह्माण्डनायकः शङ्खपाणिविधिभ्यां च पार्श्वमेरूपसेवितः शङ्खपद्मानिधीनां च कोटिभिः परिसेवितः शशाङ्कादिव्यकोटिभिः सव्यदक्षिणसेवितः शङ्खपालाध्यष्टा नागकोटिविपरिसेवितः शशाङ्कारापताङ्गादिग्रहनक्षत्रसेवितः शशिभास्करभौमादिग्रहदोषार्तिभञ्जनः शतपत्रद्वयाकारः शतपत्रार्चनप्रियः शतपत्रासमासीना शतपत्रासनस्तुतः शारीरा ब्रह्ममूलादि षडाधारा निवासकः शतपत्रासमत्पन्ना ब्रह्मगर्वाभिविभेदनः शशाङ्कर्ता जटाजूटा शरणागतवत्सलः रकाररूपो रमणो राजीवाक्षो गतः रतिशाकोटिसौन्दर्यो रविकोट्युदयप्रभः रागस्वरूपो रागग्नो रक्ताब्जप्रिय एव च राजराजेश्वरी पुत्रो राजेन्द्राविभवप्रदः रत्नप्रभाकिरीटग्रो रविचन्द्राग्निलोचनः रत्नाङ्गदा महाबाहो रत्नताटङ्कभूषणः रत्नकेयूरभूषाढ्यो रत्नाहरविराजितः रत्नकिङ्किणिकाञ्च्यादिबद्धसत्कटिशोभितः रवसंयुक्तरत्नाभानुपुराङ्घ्रिसरोरुहा रत्नकङ्कणचूल्यादि सर्वाभरणभूषितः रत्नसिंहासनासीनो रत्नशोभितमन्दिरः राकेन्दुमुखषट्कच्छ रमावाण्यादिपूजितः राक्षसामरगन्धर्वा कोटिकोट्याभिवन्दितः रणरङ्गे महादैत्या सङ्ग्रामाजयकौतुकः राक्षसानीकसंहारा कोपविष्टायुधान्वितः
राक्षसङ्गा समुत्पन्ना रक्तपाना प्रियायुधः रवयुक्ता धनुर्हस्तो रत्नकुक्कुटधारणः रणरङ्गाजयो रामा स्तोत्रश्रवणकौतुकः रम्भाघृताचि विश्वाचि मेनकाद्याभिवन्दितः रक्तपीताम्बराधरो रक्तगन्धानुलेपनः रक्तद्वादशपद्माक्षो रक्तमाल्याविभूषितः रविप्रियो रावणेशस्तोत्रसामा मनोहरः राज्यप्रदो रन्ध्रगुह्यो रतिवल्लभसुप्रियः रणानुबन्धनिर्मुक्तो राक्षसानीकनाशनः राजीवसम्भवद्वेषी राजीवासानपूजितः रमणीया महाचित्रा मायुरारूढसुन्दरः रामनाथास्तुतो रामो रकारक्षणक्रियः वकाररूपवरदो वज्रशक्त्यापयन्वितः वामदेवादिसम्पूज्यो वज्रपाणी मनोहरः वाणीस्तुतो वासवेशो वल्लिकल्याणसुन्दरः वल्लीवदनपद्मार्को वल्लिनेत्रोत्पलोदुपः वल्लीद्विनयनानन्दो वल्लिचित्तातटामृतं वल्लिकल्पालतावृक्षो वल्लिप्रिया मनोहरः वल्लीकुमुदहसेन्द्यो वल्लिभाषितसुप्रियः वल्लीमनोहृत्सौन्दर्यो वल्लिविद्युल्लतागणः वल्लीमङ्गलवेषाढ्यो वल्लिमुखवशङ्करः वल्लीकुचगिरिद्वन्द्वा कुङ्कुमाङ्कितवक्षकः वल्लीशो वल्लभो वायुसारथिर्वनुनस्तुतः वक्रतुण्डानुजो वत्सो वत्सलो वत्सरक्षकः वत्सप्रियो वत्सनादो वत्सवीरागणवृतः वारणाननदैत्यज्ञो वातापिघ्नोपदेशकः वर्णगाता मयूरस्त्रो वर्णरूपो वरप्रभुः वर्णस्थो वारणारूढो वज्रशक्त्यायुधप्रियः वामाङ्गो वामनो नयनो वचद्भूर्वामनप्रियः वरवेषाधरो वामो वाचात्पतिसमर्चितः वसिष्ठादिमुनिश्रेष्ठा वन्दितो वन्दनप्रियः वकारानृपदेवस्त्रीचोरभूतारिमोहनः नकाररूपो नादान्तो नारदादिमुनिस्तुतः नकारापीठमध्यस्थो नवाभेदी नगेश्वरः नकारानादसन्तुष्टो नागाशरणतस्थितः नकाराजपसुप्रीतो नानावेशो नगप्रियः नकाराबिन्दुनिलयो नवग्रहस्वरूपकः नकारापठनानन्दो नन्दिकेश्वरवन्दितः नकाराघण्टानिनदो नारायणा मनोहरः नकारानादश्रवणो नलिनोद्भवशिक्षकः नकारापङ्कजादित्यो नववीरादिनायकः नकारापुष्पभ्रमरो नवरत्नविभूषणः नकारानर्जशयनो नवशक्तिसमावृतः नकारावृक्षकुसुमो नाट्यसङ्गीतसुप्रियः नकाराबिन्दुनादग्नो नयग्नो नयनोद्भवः नकारापर्वतेन्द्रग्रसमुत्पन्ना सुधारिणिः नकारापेटकमणिर्नागपर्वतमन्दिरः नकाराकरुणानन्दो नादात्मा नागभूषणः नकाराकिङ्किणीभूषो नयनादृश्यदर्शनः नकारावृषभावासो नामपारायणप्रियः नकाराकमलारूढो नामानन्तसमन्वितः नकारातुरगारूढो नवरत्नादिदायकः नकारामकुटज्वाला मणिरत्नवनिधिप्रभः
नकारमूलमन्त्रार्थो नवसिद्धादिपूजितः नकारमूलनादान्तो नकारस्तम्भनक्रियः बकाररूपभक्तार्थो भवो भर्गो भयापहः भक्तप्रियो भक्तवन्द्यो भगवान् भक्तवत्सलः भक्तार्थी भञ्जनो भद्रो भक्तसौभाग्यदायकः भक्तमङ्गलदाता च भक्तकल्याणदर्शनः भक्तदर्शनसन्तुष्टो भक्तसङ्गासु पूजितः भक्तस्तोत्रप्रियानन्दो भक्ताभीष्टप्रदायकः भक्तसम्पूर्णफलदो भक्तसाम्राज्यभोगदः भक्तसालोक्यसामीप्यरूपमोक्षावरप्रदः भवौषधिर्भवघ्नश्च भवरण्यादवाल्नलः भवान्धाकारमार्ताण्डो भववैद्यो भवायुधम् भवशैलामहावज्रो भवसागरनवैकः भवमृत्युभयध्वंसी भावनातीतविग्रहः भवभूतापिशाचघ्नो भास्वरो भारतीप्रियः भाषिताध्वनिमूलान्तो भावाभावविवर्जितः भानुकोपपितृध्वंसी भारतीशोपदेशकः भार्गवीनायकः श्रीमद्भागिनीमो भवोद्भवः भावक्रौञ्चासुरद्वेषो भार्गवीनाथवल्लभः भटवीरा नमस्कृत्यो भटवीरा समावृतः भटथारागणोद्वेषो भटवीरागणस्तुतः भागीरथेयो बाष्टारो भवनाशाबरिप्रियः बखारे कलिचोरारे भूताद्युच्चाटनोद्यतः वकारासुकलासंस्थो वरिष्ठो वसुदायकः वकाराकुमुदेन्दुच्छ वकाराब्धिसुधामहयः वकारामृतमाधुर्यो वकारामृतदायकः दक्षे वज्राभिधीयुतो वामो शक्तिवरान्वितः वकारो दधिपूर्णेन्दु वकारो दधिमौक्तिकम् वकारामेघसलिलो वासवात्मजरक्षकः वकाराफलसारग्नो वकाराकलशामृतम् वकारापङ्कजारसो वसुर्वंशाविवर्धनः वकारादिव्यकमलाभ्रमरो वायुवन्दितः वकाराशशिशङ्काशो वज्रपाणिसुताप्रियः वकारापुष्पसद्गन्धो वकारातटपङ्कजम् वकाराभ्रमरध्वानो वायुस्तेजोबलप्रदः वकारावनितानाथो वश्यदृष्ट्या प्रियप्रदः वकाराफलसत्कारो वकाराज्याहुताशनः वच्चस्वी वाच्मनोतीतो वातप्यारिकृतप्रियः वकारावटमूलस्थो वकाराजलतेस्ततः वकारागङ्गवेगाब्धि वज्रमाणिक्यभूषणः वातरोगाहरो वाणी गीतश्रवणकौतुकः वकारामकारारूढो वकाराजलदेपतिः वकारामालमन्त्रार्थो वकारागृहमङ्गलम् वकारा सर्वमहेन्द्रो वकारन्यावारणः वकारा पञ्जरशूरो वलारीतनयुस्ततः वकारा मन्त्रमलया सानुमन्मन्दमारुतः वाद्यन्ताभान्तषट्क्रम्या जपान्ते शत्रुभञ्जनः वज्रहस्तासुतावल्ली वामदक्षिणसेवितः वलुलोत्पलकादम्ब पुष्पधामस्वलङ्कृतः वज्रशक्त्यादिसम्पन्न द्विषट्पाणिसरोरुहा वासनागन्धलिप्ताङ्गो वषट्करो वशीकरः वासनायुक्तताम्बूलपूरितानन्दसुन्दरः वल्लभानाथसुपुत्रो वर्णपूर्णामृतोदितः
श्रीसुब्रह्मण्य त्रिशतिस्तोत्रं सम्पूर्णम्।